ब्रह्मराक्षसादिभयनिवारणम् सर्वरोगनिवारण आरोग्यप्राप्तिः। ॐ अस्य श्री आदित्यकवचस्तोत्रमहामन्त्रस्य अगस्त्यो भगवान् ऋषिः अनुष्टप्छन्दः आदित्यो देवता श्रीं बीजं नीं शक्तिः सूं कीलकं मम आदित्यप्रासादसिद्ध्यर्थे जपे विनियोगः। कुसुम संकाशं द्विभुजं पद्महस्तकं सिन्दूराम्बरमाल्यं च रक्तगन्धानुलेपनं माणिक्यरत्नखचिता सर्वाभरणभूषितं सप्तास्वरधवाहं तु मेरुं चैव प्रदक्षिणम्। देवासुरवरैर्वन्द्यं गृणिभिः परिसेवितं ध्यायेत् पठेत् सुवर्णाभं सूर्यस्याकवचं मुदा गृणिः पातु शिरोदेशे सूर्यः पातु ललाटकम् आदित्यो लोचने पातु श्रुति पातु दिवाकरः घ्राणं पातु सदा भानुः मुखं पातु सदा रविः जिह्वं पातु जगन्नेत्रः कण्ठं पातु विभावसुः स्कन्दौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः करावज्जकरः पातु हृदयं पातु नभोमणिः द्वादशात्मकटिं पातु सविता पातु नग्धिनी ऊरू पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घमे पातु मार्ताण्डो गुल्फौ पातु द्विषाम्पतिः पादौ दिनमणि पातु पातु मित्रोऽखिलं वपुः आदित्य कवचं पुण्यमभेद्यं वज्रसन्निभं सर्वरोगभयादिभ्यो मुच्यते नात्र संशयः। संवत्सरमुपासित्वा साम्राज्य पदवीं लभेत् अनेकरत्नसंयुक्तं स्वर्णमाणिक्यभूषणम्। कल्पवृक्षसमाकीर्णं कदम्ब कुसुमप्रियम् अशेषरोगशान्त्यर्थं ध्यायेदादित्यमण्डलम्। सिन्दूरवर्णाय सुमण्डलाय सुवर्णरत्नाभरणाय तुभ्यं पद्मादिनेत्रे च सुपङ्कजाय ब्रह्मेन्द्रनारायण शङ्कराय। संरक्तचूर्णं ससुवर्णतोयं सकुङ्कुमाभं सकुशं सपुष्पं प्रदत्तमादाय च हेमपात्रे प्रशस्तनादं भगवान् प्रसीद। इति श्रीपद्मपुराणे आदित्यकवचं सम्पूर्णम्। ब्रह्मराक्षसादिभयनिवारणम् सर्वरोगनिवारण आरोग्यप्राप्तिः। ॐ अस्य श्री आदित्यकवचस्तोत्रमहामन्त्रस्य अगस्त्यो भगवान् ऋषिः अनुष्टप्छन्दः आदित्यो देवता श्रीं बीजं नीं शक्तिः
सूङ्कीलकम् मम आदित्यप्रासादसिद्ध्यर्थे जपे विनियोगः कुसुमसङ्काशं द्विभुजं पद्महस्तकं सिन्दूराम्बरमाल्यं च रक्तगन्धानुलेपनं माणिक्यरत्नखचिता सर्वाभरणभूषितं सप्तास्वरधवाहं तु मेरुं चैव प्रदक्षिणम् देवासुरवरैर्वन्द्यं द्रुणिभिः परिसेवितं जायेत्पठेत् सुवर्णाभं सूर्यस्याकवचं मुदा वृणिः पातु शिरोदेशे सूर्यः पातु ललाटकम् आदित्यो लोचने पातु श्रुति पातु दिवाकरः घ्राणं पातु सदा भानुः मुखं पातु सदा रविः जिह्वं पातु जगन्नेत्रः कण्ठं पातु विभावसुः स्कन्दौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः करावज्रकरः पातु हृदयं पातु नभोमणिः द्वादशात्मकटिं पातु सविता पातु नग्धिनी ऊरू पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घमे पातु मार्ताण्डो गुल्फौ पातु द्विषाम्पतिः पादौ दिनमणि पातु पातु मित्रोऽखिलं वपुः आदित्य कवचं पुण्यमभेद्यं वज्रसन्निभं सर्वरोगभयादिभ्यो मुच्यते नात्र संशयः संवत्सरमुपासित्वा साम्राज्य पदवीं लभेत् अनेकरत्नसंयुक्तं स्वर्णमाणिक्यभूषणम् कल्पवृक्षसमाकीर्णं कदम्बकुसुमप्रियम् अशेषरोगशान्त्यर्थं ध्यायेदादित्यमण्डलम् सिन्दूरवर्णाय सुमण्डलाय सुवर्णरत्नाभरणाय तुभ्यं पद्मादिनेत्रे च सुपङ्कजाय ब्रह्मेन्द्रनारायण शङ्कराय संरक्तचूर्णं ससुवर्णतोयं सकुङ्कुमाभं सकुशं सपुष्पं प्रदत्तमादाय च हेमपात्रे प्रशस्तनादं भगवान् प्रसीदा इति श्रीपद्मपुराणे आदित्यकवचं सम्पूर्णम्। ब्रह्मराक्षसादिभयनिवारणम् सर्वरोगनिवारण आरोग्यप्राप्तिः। ॐ अस्य श्री आदित्यकवचस्तोत्रमहामन्त्रस्य अगस्त्यो भगवान् ऋषिः अनुष्टप्छन्दः आदित्यो देवता श्रीं बीजं नीं शक्तिः सूं कीलकम् मम आदित्यप्रासादसिद्ध्यर्थे जपे विनियोगः।
పద్మనాశం ద్విభుజం పద్మహస్తకం సింధూరాంబరమాల్యం చ రక్తగంధానులేపనం మాణిక్యరత్నఖచిత సర్వాభరణభూషితం సప్తాస్వరధవాహం తు మేరుం చైవ ప్రదక్షిణం దేవాసురవరైర్వంద్యం గృణిభిః పరిసేవితం ధ్యాయేత్పఠేత్ సువర్ణాభం సూర్యస్య కవచం ముద గృణిః పాతు శిరోదేశే సూర్యః పాతు లలాటకం ఆదిత్యో లోచనే పాతు శృతి పాతు దివాకరః घ्राणं पातु सदा भानुः मुखं पातु सदा रविः जिह्वं पातु जगन्नेत्रः कण्ठं पातु विभावसुः स्कन्दौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः करावज्रकरः पातु हृदयं पातु नभोमणिः द्वादशात्मकटिं पातु सविता पातु नग्धिनी ऊरू पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घमे पातु मार्ताण्डो गुल्फौ पातु द्विषाम्पतिः पादौ दिनमणिः पातु मित्रोऽखिलं वपुः आदित्य कवचं पुण्यमभेद्यं वज्रसन्निभं सर्वरोगभयादिभ्यो मुच्यते नात्र संशयः संवत्सरमुपासित्वा साम्राज्य पदवीं लभेत् अनेकरत्नसंयुक्तं स्वर्णमाणिक्यभूषणम् कल्पवृक्षसमाकीर्णं कदम्बकुसुमप्रियम् अशेषरोगशान्त्यर्थं ध्यायेदादित्यमण्डलम् सिन्दूरवर्णाय सुमण्डलाय सुवर्णरत्नाभरणाय तुभ्यं पद्मादिनेत्रे च सुपङ्कजाय ब्रह्मेन्द्रनारायण शङ्कराय संरक्तचूर्णं ससुवर्णतोयं सकुङ्कुमाभं सकुशं सपुष्पं प्रदत्तमादाय च हेमपात्रे प्रशस्तनादं भगवान् प्रसीदा इति श्रीपद्मपुराणे आदित्यकवचं सम्पूर्णम्।